इयम् आकाशवाणी दिल्ली अस्ति। संस्कृतसौरभम् इति कार्यक्रमस्य अन्तर्गतं श्रूयन्तां सौहार्दवार्ताः, यस्य शीर्षकमस्ति संस्कृते AI इति कृत्रिमबुद्धिमत्तायाः भूमिका। वार्ताकारो वर्तते युवराज भट्टराई। अद्य यदा वयम् एकविंश्यां शताब्द्यां नूतने परिवेशे जीवामः, तदा विभिन्नवैज्ञानिकान् विषयान् आलक्ष्य समस्तस्यापि विश्वस्य ध्यानं संस्कृतं प्रति समाकृष्टमस्ति। एतेषु महत्त्वपूर्णाः वर्तन्ते योग, आयुर्वेद, खगोल, भूगोल, नक्षत्रविद्या चेत्यादयः। एतत् सर्वं भारतीयशास्त्रीयपरम्परायाः महत्त्वपूर्णम् अङ्गं वर्तते। समस्तापि शास्त्रीयपरम्परा संस्कृतभाषायामेव उपनिबद्धा अस्ति। अनया दृश्या अपि समेषां ध्यानं संस्कृतं प्रति एतदर्थमपि आकृष्टमस्ति, यतोहि संस्कृते अन्याः अपि भूरि विद्याः कलाः च निहिताः सन्ति। संस्कृतवाङ्मये न केवलं वेद, उपनिषद, रामायण, महाभारत, पुराण, ज्योतिष, दर्शन, साहित्य, योग, आयुर्वेद, खगोल, भूगोल चेत्यादयः विषयाः एव सन्ति, अपितु आध्यात्मिकतया साकं वैज्ञानिकता अपि अत्र प्राचुर्येण समुपलभ्यते। एतत्तु विदितमेव यत् एषः अत्याधुनिकः समयः आर्टिफिशियल् इंटेलिजेन्स् इत्यस्याः कृत्रिमबुद्धिमत्तायाः अस्ति। अत्रैष रोचकः प्रसङ्गः अस्ति यत् देववाणी अपि कृत्रिमबुद्धिमत्तायाः क्षेत्रे महत् योगदानं ददाति। अनेन संस्कृतस्य वैज्ञानिकता अपि सुतरां प्रमाण्यते। AI अर्थात् कृत्रिमबुद्धिमत्ता संगणकविज्ञानस्य एका शाखा अस्ति, या सामान्यतया मानवबुद्धेः आवश्यकतां सम्पूरयितुं समर्थानां प्रणालीनां, यन्त्राणां च निर्माणे केन्द्रीभूता अस्ति। कृत्रिमबुद्धिमत्तायाः कार्येषु जनसमस्या निराकरणं, शिक्षणं, नैसर्गिकभाषायाः अवगमनं, प्रतिमानानाम् अभिज्ञानं, निर्णयविधानं च समाविशन्ति। AI इत्यस्य संस्कृतसाहित्यस्य च सम्बन्धः संस्कृतसाहित्यस्य अध्ययनार्थं, विश्लेषणार्थं, व्याख्यार्थं, संरक्षणाय, वर्धनाय च AI प्रौद्योगिकीनां सम्भाव्यप्रयोगे निहितः अस्ति। AI इत्यस्य उपयोगेन संस्कृतस्य परिष्कारे, समुन्नयने च बहवः उपायाः कर्तुं शक्यन्ते। AI इति कृत्रिमबुद्धिमत्ताद्वारा संस्कृतपाठानां, विषयाणां च सम्यक् विश्लेषणं, व्याख्यानं च विधातुं शक्यते। AI द्वारा प्राचीनसंस्कृतग्रन्थानां विश्लेषणेन सह तेषां डिजिटल् इति आङ्किकीकरणे चापि साहाय्यं प्राप्तुं शक्यते, येन विदुषां, शोधकर्तॄणां च कृते AI अतोऽपि अधिका सुलभा भविष्यति। भाषासंसाधनप्रसङ्गे चापि एषः अनुवादार्थं, भावनाविश्लेषणार्थं, भाषाबोधार्थं, लेखनप्रसङ्गे च संस्कृतग्रन्थेषु नैसर्गिकभाषासंसाधनेऽपि नैके AI प्रविधयः प्रयोक्तुं शक्यन्ते। AI द्वारा संस्कृतस्य जटिलव्याकरणस्य, भाषाविज्ञानस्य, साहित्यस्य च सरलीकरणे, अध्ययने वा सहायता भविष्यति। भाषाशिक्षकाणां, भाषाविदां चापि अनेन सहायता भविष्यति। आर्टिफिशियल् इंटेलिजेन्स् इत्यस्य प्रयोगः संस्कृतस्य प्रचाराय अतोऽपि प्रशस्यते। संस्कृतं देवभाषा, सर्वविद्यानाम् आदि, धर्मस्य शाश्वत सर्वस्य च मूलं वर्तते इति तु विदन्त्येव भवन्तः। धनुर्वेदस्य, व्याकरणस्य, काव्यशास्त्रादीनां च बृहत् ज्ञानं संस्कृते परिव्याप्तमस्ति। एवं सत्यपि संस्कृतं सामान्यतया लोकेभ्यः कठिनं वर्तते इति आक्षिप्यते। संस्कृतस्य प्रचाराय योग्याः उपायाः अपि AI द्वारा उपलब्धाः भवन्ति। ये बुद्धिमन्तः योगक्षेमं विचिन्वन्ति, ते आत्मानम् अपि योगिनम् आत्मनि समदर्शयेयुः। AI सदृशानाम् आधुनिकसंसाधनानाम् उपयोगं संस्कृतस्य ज्ञानवर्धनाय, शिक्षणाय च कुर्युः। तत्र आर्टिफिशियल् इंटेलिजेन्स् AI इति नाम्ना दक्षशिक्षा संस्कृतस्य प्रचारे महत्त्वं धारयति। AI अद्यतनीयायाः दक्षशिक्षायाः प्रदाने भृशम् उपयोगी अस्ति।
सर्वे च सरलतया आधुनिकं संस्कृतज्ञानम् अनेन प्राप्तुं शक्नुवन्ति। संस्कृते प्रचाराय AI साधनं मुख्यलाभमिमं प्रददाति यद् अनेन शिक्षिताः युवानः संस्कृतस्य अध्ययनेन समग्रशिक्षायाः प्राप्तिपूर्वकं दक्षशिक्षायाः लाभपूर्वकं च आधुनिकं प्रौद्योगिकीयज्ञानमपि प्राप्नुवन्ति। संस्कृते ज्ञानं प्राप्य ते उपनिषदां ज्ञानलाभम् अथवा संस्कृते अनुवादं चेत्यादिकमपि कर्तुं शक्नुवन्ति। AI इति योग्यानां विद्यार्थिनां कृते संस्कृते प्रवृत्तिं बद्ध्वा संस्कृते ज्ञानं प्रापयति। अत्र वाचनं विकसितं भवति, लेखनं विकसितं भवति। AI संस्कृते अध्ययने अध्यापने च नितरां सहायकं भवति, अर्थात् विशेषज्ञानं प्रददाति। संस्कृते अनेके ग्रन्थाः ये अन्यभाषासु साम्प्रतं यावत् अनुदिताः न लभ्यन्ते, तेषु ग्रन्थेषु अनुवादः सहजीकर्तुं AI इति संस्कृते अध्ययने अनुवादे च सहायकं जायते। AI अत्र उपयुज्यते संस्कृते एतत् शिक्षकस्य भावनाम् अनुकरोति। तद् योग्यानां विद्यार्थिनां शङ्कानां निर्मूलनाय एतस्मात् संसाधनात् सहायता सम्भवति। संस्कृते सर्वथा समृद्धिः इष्यते चेत् वर्तमाने युगे अस्य AI साधनस्य बुद्धिपूर्वकम् उपयोगः कर्तव्य एव। एवं AI योग्यानां विद्यार्थिनाम् अध्ययने संस्कृतप्रचारे च महत्त्वपूर्णां भूमिकां निर्वहति। तथापि संस्कृते AI प्रयोगे सर्वेषां निरीक्षणस्य सूक्ष्ममतिरपि आवश्यकी भवति। साधनमेतत् अधुनावधि संस्कृते तावत् बहु निष्णातं नास्ति, अतः त्रुटीनां निरीक्षणं संशोधनं चापि अपेक्ष्यते। एतत्तु विदितमेव यत् आर्टिफिशियल् इंटेलिजेंस इति कृत्रिमबुद्धिमत्तायाः प्रारम्भः 50-उत्तर-19-शततमे वर्षे समारब्धः आसीत्। आर्टिफिशियल् इंटेलिजेंस इत्यस्य अभिप्रायं तु कृत्रिमरीत्या विकसिता बौद्धिकक्षमता इति अस्ति। अनेन AI साधनेन एका सङ्गणकीया पद्धतिः विरच्यते यच्च तदाधारे एव प्रचालयितुं प्रयत्यते, यस्य आधारे मानवमस्तिष्कं कार्यं करोति। साम्प्रतिके समये AI साधनस्य समेधितम् अतिशयमहत्त्वं निध्याय सर्वकारः अपि विद्यालयेषु, महाविद्यालयेषु, विश्वविद्यालयेषु च छात्रेभ्यः AI इत्यस्य शिक्षणार्थं सविशेषम् उपक्रमान् चालयति। राष्ट्रीयस्तरे आर्टिफिशियल् इंटेलिजेंस इत्यस्य कार्यक्रमाणां रूपरेखा निर्माणार्थं नीति आयोगस्य उपाध्यक्षस्य राजीव कुमारस्य अध्यक्षतायाम् एका समितिरपि संघटिता अस्ति, यत्र प्रशासनस्य प्रतिनिधीन् अतिरिच्य शिक्षाकोविदाः, औद्योगिकजगतः विभूतयश्चापि प्रतिनिधित्वेन प्रचिताः भवन्ति। एतदपि अवधेयं वर्तते यत् सर्वकारेण वित्तसंकल्पना पत्रके 5th जनरेशन टेक्नोलॉजी स्टार्टअप अर्थात् पंचम पीठिका प्रविधि उपक्रमस्य कृते भूरि मूल्यस्य प्रावधानं विहितं वर्तते, यत्र आर्टिफिशियल् इंटेलिजेंस इति कृत्रिम बुद्धिमत्ता अपि विशिष्टरूपेण समाविष्टा वर्तते। एतद् अतिरिच्य प्रशासनेन आर्टिफिशियल् इंटेलिजेंस इति कृत्रिम बुद्धिमत्ता क्षेत्रे शोधस्य, प्रशिक्षणस्य, मानव संसाधनानां कौशलविकासानां च संवर्धनपराः योजनाः निर्मीयन्ते। अनेन सिद्ध्यति यत् संस्कृतम् आधुनिकविज्ञानस्य आधुनिकतम उपक्रमस्य AI इति कृत्रिमबुद्धिमत्तायाः विकसने, तदुपयोगे च सर्वथा सर्वदा उपयुक्तं वर्तते। इत्थम् इदमपि प्रमाण्यते यत् संस्कृतं विश्वस्य सत्यामपि सर्वप्राचीनभाषायां चिरनवीना भाषा एव वर्तते। यतो हि एकतस्तु संस्कृतवाङ्मयस्य सर्वाणि तत्त्वानि आधुनिक वैज्ञानिक तथ्ययुतानि विद्यन्ते, तत्रैव एते विषयाः कृत्रिम बुद्धिमत्ता कृतेऽपि विज्ञानस्य सम्मुखे सुतरां नैजम् अतुलितं सामर्थ्यं द्योतयन्ति। अतः एवं वक्तुं पार्यते यत् देवगणपूतायां ऋषिमुनि साधितायां देववाण्यां AI इति कृत्रिम बुद्धिमत्तायाः मानवीय बुद्धिमत्तायाः
प्रत्ययः च युगपदेव निदर्शनं प्राप्यते। अस्मिन्नेव प्रसङ्गे अहम् अत्र प्रतिपादयितुम् इच्छामि यत् भारतस्य सर्वोच्च वैज्ञानिकसंस्थानस्य इसरो इति भारतीयान्तरिक्षानुसन्धान संघटनस्य अध्यक्षस्य एस् सोमनाथ वर्यस्य तत् सबलं व्याहरणं यत्र अमुना प्रोक्तमासीत् यत् आर्टिफिशियल् इंटेलिजेंस इत्यस्मिन् क्षेत्रे मशीन् लर्निंग इति यान्त्रिकाध्ययन क्षेत्रे च कर्मरतानां वैज्ञानिकजनानां संस्कृतभाषा नूनमेव रुचिविषया भवति। चन्द्रयानस्य सफल प्रक्षेपण प्रेषणे आदित्ययानस्य च प्रवर्तने संस्कृतग्रन्थेषु निहितगूढज्ञानस्य महद् योगदानं वर्तते। इसरो प्रमुखस्य एतद्वचनं संस्कृतस्य कृत्रिमबुद्धिमत्तया सह संयोजने महान् प्रभावः जनजनेषु प्रसारयति। नैके जनाः संस्कृतस्य AI इत्यस्य साधनस्य च सम्प्रवर्धने उपयुक्तता प्रतिपादने विभिन्नेषु शोधकार्येषु प्रायोगिकाभ्यासकार्येषु च संलग्नाः वर्तन्ते। एतदर्थं च ते अनेकानां ग्रन्थानां शोधानुशीलने संरताः सन्ति। इत्थं संस्कृतस्य सार्वकालिकी उपयुक्ता चापि सिद्ध्यति। वस्तुतः संस्कृतस्य वैज्ञानिकता प्रतिपादने पाणिनीय अष्टाध्याय्याः व्याकरणग्रन्थस्य समुल्लेखः सर्वैः भाषाकोविदैः शिक्षाशास्त्रिभिः वैज्ञानिकैश्च विधीयते। अस्य ग्रन्थस्य बृहल्लम्बायमानानां विषयाणां सूत्ररूपेण प्रतिपादनस्य या शैली आचार्येण आविष्कृता सा वस्तुतः AI इति कृत्रिमबुद्धिमत्ता कृतेऽपि नितरां प्रशस्यते इति मन्तव्यमस्ति विदुषाम्। अस्मिन् प्रसङ्गे एतदपि उल्लेखनीयं यत् नासा इति अमेरिकीयवैज्ञानिकशोधकेन्द्रस्य रिक् ब्रिक्स् ओराक्स् इत्याख्येन एकेन वैज्ञानिकेन लिखिते संस्कृतस्य AI क्षेत्रे योगदानविषयके एकस्मिन् शोध आलेखे अमुना प्रोक्तं यत् विगतेषु 20 वर्षेषु प्राकृतिकभाषाणां संगणकीय AI माध्यमेषु निर्विवादरीत्या प्रतिपादनार्थं परिकल्पनार्थं च बहुकालः परिश्रमः धनं च समेत्य महान् प्रयत्नः आचरितः। किन्तु संस्कृतम् अतिरिच्य प्रायः अन्याः सर्वाः नैसर्गिकभाषाः संगणकसंसाधनाय AI इति माध्यमेन सुलभीकर्तुं तावत् नैव उपयुक्ताः सिद्धा यावत् संस्कृतम्। यतोहि प्राकृतिकभाषाणां वाक्यविन्यासेन अर्थेन च व्यक्तैः सम्बन्धैः सह तार्किकसम्बन्धानां समानान्तररूपेण विनिर्मितानां योजनानां सम्यक् सामञ्जस्यं नैव भवति। अनेन भाषाविज्ञानस्य मतानुसारेण AI क्षेत्रे भूरि कार्यं कृतं। किन्तु तथापि भाषाविज्ञानस्य माध्यमेन सर्वासां भाषाणां कृत्रिमबुद्धेः च क्षेत्रेषु बहूनां कार्याणां प्रतिपादनस्य अनुभवस्य आधारेण अमुना प्रोक्तं यत् भाषाविज्ञानानुकूलं कार्यं AI कृते तावत् सुष्ठु नैव सिद्धं। किन्तु एकैव भाषा संस्कृतमस्ति या प्रायः सहस्रवर्षपर्यन्तं स्वकीय पर्याप्तसाहित्ययुक्ता जीविता वाच्यभाषा आसीत् अस्ति च। एषा एव चिरनवीना संस्कृतभाषा कृत्रिमबुद्धेः कृते अत्र नितराम् उपयुक्ता अस्ति। भवद्भिः श्रूयते स्म संस्कृतसौरभम् इति कार्यक्रमस्य अन्तर्गतं सौहार्दवार्ता, यस्य शीर्षकम् आसीत् संस्कृते कृत्रिमबुद्धिमत्तायाः भूमिका। वार्ताकारश्च आसीत् युवराजः भट्टराई। अनेन साकमेव एषः कार्यक्रमः सम्पन्नताम् एति। नमो नमः।